श्रीगुरुभ्यो नमः। अद्य पूर्वाह्नादारभ्य एतावत्पर्यन्तं ज्योतिषविभागीय ज्योतिषविद्याशाखीय राष्ट्रीयसङ्गोष्ठी अत्र प्रावर्तत। तत्र समारोपसत्रे वयम् इदानीं स्मः। अस्मिन् सत्रे आध्यक्षं वक्ष्यन्ति परिसरस्य निदेशकाः हंसधर झा महाभागाः। पुनश्च अस्मान् उद्बोधयितुं समायाताः सन्ति ईश्वरभट्टवर्याः, पुनः ईश्वरन्वर्याः। एतेभ्यः समयस्मिन् स्वागतं व्याहरामि। इदानीं सत्रस्य निर्विघ्न परिसमाप्त्यर्थं मङ्गलमाचरति माधव शर्मा, ज्योतिष आचार्य द्वितीयवर्षीय छात्रः। सर्वेभ्यः मे प्रणामः। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुम पंकयुतं रविरुद्र पितामह विष्णुनुतं हरिचन्दन कुम पंकयुतं मुनिवृन्द गणेन्द्र समानयुतं तव नौमि सरस्वती पादयुगं रविरुद्र शशिशुद्ध सुधाहिम धामयुतं शरदम्बरबिम्ब समानकरं बहुरत्न मनोहर कान्तियुतं तव नौमि सरस्वती पादयुगं रविरुद्र भवसागरमार्जन भीतिनुतं प्रतिपादितसन्तति कारमिदं विमलादिक शुद्ध विशुद्धपदं तव नौमि सरस्वती पादयुगं रविरुद्र गुणनैककुलस्थिति भीतिपदं गुणगौरवगर्वित सत्यपदं कमलोदर कोमलपादतलं तव नौमि सरस्वती पादयुगं रविरुद्र पितामह विष्णुनुतं हरिचन्दन चर्चित पंकयुतं मुनिवृन्द गणेन्द्र समानयुतं तव नौमि सरस्वती पादयुगं तव नौमि सरस्वती पादयुगं। धन्यवादः। धन्यवादः। इदानीम् अभ्यागतेभ्यः सर्वेभ्यश्च स्वागतं व्याहरति अभिषेक गौतमवर्यः। अत्र ज्योतिषशास्त्रस्य एकदिवसीय राष्ट्रीयसङ्गोष्ठ्याः समापनसत्रे समारभ्यमाने स्वागतक्रमे च समुपस्थिते मञ्चासीनानां विद्वत्मनीषिणां स्वागतं स्वकीयं कर्तव्यं प्रतिजाने मंचे
अभ्यगताः रूपेण विराजन्ते ज्योतिषशास्त्रस्य मरमज्ञाः केन्द्रीयसंस्कृतविश्वविद्यालयस्य ज्योतिषविभागाध्यक्षाः प्रोफेसर् ईश्वरभट्ट महोदयाः भवतां हार्दिकम् अभिनन्दनं स्वागतं च व्यवहरामि। अत्र सारस्वत अतिथिरूपेण विराजन्ते आचार्य EN ईश्वर, हेड ऑफ डिपार्टमेंट गवर्नमेंट संस्कृत कॉलेज केरला, ततः ज्योतिषशास्त्रस्य विद्वद् मूर्धन्यः भवतामपि गौरवपूर्ण उपस्थित्याः वयं सर्वे कृतकृत्याः स्मः। अत्र अध्यक्षरूपेण विराजन्ते अस्माकं निदेशकाः गुरुचरणाः, अस्मद् अनुग्रहार्थं गौरवपूर्ण उपस्थित्याः वयं सर्वे कृतकृत्याः स्मः। अत्र उपस्थिताः शिक्षाशास्त्रस्य विभागाध्यक्षाः प्रोफेसर रामचंद्रुल बालाजी, तेषामपि अहं विभागपक्षतः हार्दिकं स्वागतम् अभिनन्दनं च करोमि। अत्र उपस्थिताः ज्योतिषविभागसमन्वयकाः तथा डॉक्टर रामानंद भट्टवर्यः, डॉक्टर प्रजापतिवर्यः, ब्रजेश पाठक महोदयः, अन्यः सर्वे छात्रछात्राश्च सर्वेषां हार्दिकम् अभिनन्दनं स्वागतं च करोमि। कृतकृत्याः वयं जाताः भवतां मार्गदर्शनेन, लब्ध्वा अस्माभिर्गति नवीना नूतना च या इति उक्त्वा धन्यवादः। सम्प्रति आचार्यान् ईश्वरभट्टवर्यान् सम्प्रार्थये अस्मान् छात्रांश्च लक्ष्यीकृत्य उद्बोधनं कुर्वन्तु इति। युवन्तः प्रविश्य मम वाचीमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। वागीशाद्यासमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननम्। नमस्सभाई। राष्ट्रीय संगोष्ठी या वर्तते एकदिवसात्मिका, तस्याः संगोष्ठ्याः अध्यक्षवर्याः अस्य परिसरस्य प्राणभूताः आचार्याः श्रीमन्तः हौसर् झावर्याः सारस्वतातित्वेन अस्माकं मध्ये विराजन्ते आचार्याः EN ईश्वरन्वर्याः। इदमिदानीम् अस्माकं मध्ये विराजन्ते शिक्षाशास्त्रे कृतभूरिपरिश्रमः आचार्यः बालाजीवर्यः, ज्योतिषविभागस्य समन्वयकाः, ज्योतिषशास्त्रे कृतभूरिपरिश्रमः युवानः डॉक्टर विजेन्द्र अडिगवर्यः, एवं अस्मिन् प्रातरारभ्य पत्रवाचनादिकं कृतवन्तः डॉक्टर सुधांशु कुमार नंदवर्याः, डॉक्टर रामानंद भट्टवर्याः, डॉक्टर ब्रजेश पाठकवर्याः एवं डॉक्टर अभिषेक गौतमवर्याः। उपस्थिताः सर्वेपि छात्राः छात्रश्च। परमहर्षस्य विषयः एकदिवसात्मिका राष्ट्रीय संगोष्ठी शिक्षाक्षेत्रस्य चयने ज्योतिषशास्त्रस्य भूमिका इति विषयमधिकृत्य इदमिदानीं सम्पन्ना वर्तते। प्रायः समापनसत्रे वयं स्मः। आचार्य ईश्वरन् वर्याणां बहुविस्तृतं व्याख्यानं भवद्भिः श्रुतम्, अत्यन्तं मधुरमासीत्। बहवः विषयाः यद्यपि अस्माभिः एतादृश विदुषां पक्षतः ग्रहणीयाः सन्ति, तेषां चिन्तनक्रमः यद्यपि
वराहस्य यथा चिन्तनक्रमः अस्ति तदनुरूपमेव वर्तते। होरायां तु व्याख्यायां क्रियतां श्रमः दैवज्ञेन विशेषेण फलमादिष्टुमिच्छता इति प्रश्नमार्गकारः यद्वचनं वदति तदेव वचनस्य किमुच्यते तदेव वचनस्य सार्थकताम् इमे भजन्तः आसन् एतेषां तथा एतद् व्याख्यानमासीत्। एवमेव अन्येषां पत्रवाचनादिकं बहु समीचीनमासीत्। छात्राः सश्रद्धया अस्मिन् कार्यक्रमे समवेताः आसन्। स्वीय पत्राण्यपि प्रस्तावितवन्तः। आचार्य डॉक्टर रामानंद भट्टवर्याणामपि बहु एतद् महत्त्वपूर्णं व्याख्यानं तत्र विशिष्टानां विषयाणामपि तन्मध्ये समावेशं कृत्वा उपस्थापितमासीत्। अतः तेषां कृते अभिनन्दनानि। नवीनतया अस्माकं अडिगवर्याः तस्य नाम किं जैमिनेः विषये तद्वशात् नाम जैमिनी सूत्रवशात् आजीविका चिन्तनक्रमे यः विशिष्टः मार्गः विद्यते तद्विषयेपि उपस्थापनं कृतं। राशितप्राणाः इत्युच्यते। प्राणशक्तिः राशितः एव लभ्यते। तत् जैमिनेः परमं सूत्रं। विशिष्टं सूत्रम् अन्यदेकम् अस्ति सैष्टे बन्धमोक्षयोः इति एकं सूत्रमस्ति। आत्मकारकः इष्टे सति सः बन्धनस्य मोक्षस्यापि कारको भवति इति। तादृशविषयं भवतां पुरस्तात् इमे बहु विशिष्टरूपेण उपस्थापितवन्तः। अतः तेषामपि बहु समीचीनम् एतद् व्याख्यानमासीत्। अन्येपि ये पत्रप्रस्तौतारः बहु सम्यक् उपस्थापनं कृतवन्तः। तेभ्यः भूरिशः अस्माकं पक्षतः अभिनन्दनानि वक्ष्यन्ते। इदानीम् अस्माकं मध्ये बालाजीवर्याः कुतूहलेन समागताः सन्ति इति तेषामपि उपस्थित्या इयं सभा मधुरा सम्पन्ना इति चिन्तयामि। तेभ्योऽपि अभिनन्दनानि। अस्माकम् आचार्यवर्याः डॉक्टर हंसर्झा महाभागाः यद्यपि तेषां तु गतिः गणितशास्त्रे परन्तु फलितमपि तद्वद् यथा गणिते गतिर्वर्तते तद् फलितेपि ते बहु सम्यक् उपस्थापयन्ति। समाना गतिर्वर्तते। तादृशपण्डिताः भवतां पुरस्तात् भवतां पुरतः अस्मिन् परिसरे निर्देशकत्वेन कार्यं कुर्वन्तः सन्ति। तेषां किमुच्यते विजन् यदस्ति दृष्टिः यदस्ति तद् बहु समीचीनमस्ति। परिसरस्य उन्नत्यै तैः क्रियमाणः कार्यक्रमः बहु समीचीनः वर्तते। अतः तेभ्योऽपि भूरिशः अहं विभागस्य पक्षतः अभिवन्दनं च करोमि। अन्येभ्यः उपस्थितेभ्यः भूयः अभिनन्दनानि उक्त्वा वाग्व्यापारात् विरमामि। धन्यवादाः। प्रणामः। आचार्येभ्यः अवसरेऽस्मिन् कृतज्ञं विनिवेदयामि। इदानीं प्रार्थयामि ईश्वरन्वर्यान् अस्मान् छात्रांश्च उद्बोधयन्तु इति। नमो नमः श्री गुरुपादुकाभ्यम्। अध्यक्ष पदे विराजमानाः एतस्याः पाठशालायाः सर्वस्वभूतः आचार्य हंसधर झा महाभागाः यथा नाम तथा तस्य प्रवृत्तिः अपि हंसधरः इति अस्ति। संन्याससम्प्रदाये यथा हंसः परमहंसः इति पदवी अस्माभिः कल्प्यते। अत्र शृङ्गगिरौ श्रीशङ्करभगवत्पादानां पादस्पर्शभूत एतस्य आश्रमभूतस्य स्थाने हंसधरः एव नेतृत्वं करोति इति महत् सौभाग्यम्। अत्र अन्य एकः विशेषः अस्ति। बहुकालतः अहं मम श्रवणपथे
अन्यः कश्चित् ईश्वरः इति श्रूयते स्म। यदा देहल्यां राष्ट्रीयसंस्कृतसंस्थाने तस्मिन् काले अपि भिन्नभिन्नकार्यार्थं गच्छामि, ततः अपि ते वदन्ति स्म, किन्तु साक्षात् दर्शनम् एतावत् न सञ्जातं। तस्य भाग्यमपि अत्र प्राप्तं, तेषां पाण्डित्यमपि अनुभोक्तुम् अवसरः लब्धः इति। सर्वोपरि मम अत्यन्त आनन्दस्य विषयः अस्ति मम गुरुचरणानां बालाजी महोदयानाम् उपस्थितिः। शृङ्गगिरिप्राप्तिः इत्युक्ते मम आनन्दस्य विषयः इति अहं प्रारम्भे उक्तवान्, तस्य एकं कारणं बालाजी महोदयाः। 96तमे वर्षे केरळराज्ये कालडी सर्वकलाशाला इति संस्कृतसर्वकलाशाला, अधुना यूनिवर्सिटी ऑफ संस्कृत इति न, यूनिवर्सिटी ऑफ संस्कृत OFF संस्कृत इति कृत्वा तत्र कार्यं करोति। तत्र पूर्वं तथा नासीत्, महारथाः आचार्याः आसन्, तेषां शिक्षणे अपि अस्माभिः भाग्यं प्राप्तमासीत्। अस्माकं मार्गनिर्देशने पठनं पाठनं कथं करणीयम् इत्यस्य निर्देशने आचार्य बालाजी महोदयानां इदानीमपि प्रातः स्मरणायां तस्य कार्यं सर्वम् अस्ति, अतः प्रातस्मरणीयाः। तद् अत्यन्त आनन्दस्य विषयः अस्ति। एवम् अत्रत्य भवतां विभागस्य अध्यक्षः विजयानन्द अडिगा महाभागः केरळे गुरुवायूर् परिसरे बहुकालम् इति न वक्तव्यं, तथापि अल्पकालं वा तत्र कार्यं कृतवान् आसीत्, ततः परिचयः। एवं सर्वं कृत्वा मम अत्यन्तः सन्तोषः, भवताम् अत्र युवकाः विभागे शक्तिधराः सन्ति इति। छात्राः अपि बहु उत्साहिनः, यदा सर्वेषु कार्येषु प्रबन्धावतरणे अपि सम्यक् लघु लघु मार्गनिर्देशेन अग्रे सम्यक् प्रबन्धं कारयितुं ते शक्नुवन्ति, कर्तुमपि शक्नुवन्ति इति अनुभवः अस्माकम्। अत्र उद्बोधनं किमपि कर्तुम् अहं न शक्नोमि, कारणं प्रातःकालतः ममैव वाक्यं भवन्तः शृण्वन्तः भवन्ति। अतः किञ्चित् यदा एवमेव वयं पठन्तः स्मः, तेन सह प्रायोगिक अन्वयः करणीयः, तदा एव शास्त्रस्य प्राबल्यं भवति। कस्य सिद्धान्तः प्रबलः, आचार्याः बहवः सन्ति, तेषु कस्य सिद्धान्तः प्रबलः इति कथं निर्णेतुं शक्यः? फलप्रवचने कस्य उपयोगः, फलप्रवचने कस्य साफल्यं, तस्य अन्येषाम् आचार्याणाम् अस्माकं कः विरोधः? ते अस्माकं दृष्टिपथे अपि न सन्ति, तथापि तेषां विषये अस्माकं कोऽपि विरोधः कोऽपि नास्ति। किन्तु अस्माकम् इदानीन्तनकाले शास्त्रे प्रयोगसामर्थ्यं यस्य तद् शुद्धं शास्त्रं, तथा अस्माकं विचारः अस्ति। तदेव अस्माकं ईश्वरभट्टमहाशयः मम कृते किमपि पट्टं दत्तवान्, पदवीं दत्तवान्। इदानीम् अहम् अन्य सर्टिफिकेट् उपरि सर्टिफिकेट् इति अहं तस्य विषये चिन्तयामि। मम तु पक्षः तत्र वाराही पद्धतिः मम इष्टा पद्धतिः, तदाधारेण अस्माकं कार्यं। भवतामपि अहं चिन्तयामि, यदि जनानां भूत भावि वर्तमानम् अतीत अनागत वर्तमान काल विषय फल विशेष ज्ञानम् इच्छन्ति भवन्तः, तर्हि नियमेन आचार्यवराहः, सिद्धान्तिकः सूर्यः, आर्यभटः, शुद्धदृग्गणितपर्यन्तं सैद्धान्तिकाः ये सन्ति, तेषाम् आश्रयः एव मार्गः। प्रामाणिकं भागं यदस्ति तद् सम्यक् पठित्वा तस्य फलभागे अन्वयः कर्तव्यः, तदुपयुज्य फलकथनं करणीयं। तथा एव सर्वत्र सार्वदेशिकदृष्ट्या अस्माभिः फलं कथयितुं शक्यते। नो चेत् केरळतः कर्णाटकम् आगत्य अहं फलं किमपि कर्तुं न शक्नोमि।
कारणम् अत्रत्य देशकालसम्प्रदायः भिन्नः, तत्रत्य भिन्नः, शास्त्रे तत्रत्य व्यवहारः स्यात्। किन्तु गणितपद्धत्या अनुगुणं वयं वदामश्चेत् तत्रत्य शास्त्रमेव अत्रत्यापि शास्त्रं, शब्दभेदः एव भवति। यदा वराहः वदति किल, किं शब्दभेदे किम् अमन्त्रको इति वदति किल संहितायाम्। अतः तादृशदृष्ट्या अस्माभिः ज्योतिषशास्त्रस्य समीपनं कार्यं। तत्र प्रबलम् अस्ति साधना इति, गुरुभक्त्या शास्त्रस्य साधना कार्या इति। सिद्धमन्त्रः जानाति जातकम् इति वदति। तस्य अन्यः विशेषः कः अस्ति इत्युक्ते सः ऊहापोहपटुः भवेत्। अवसरम् अनुसृत्य शास्त्रस्य शब्दान् उपयुज्य ऊहं कृत्वा तस्य अपोहं सम्पाद्य वक्तव्यं। तदेव ऊहापोहपटुत्वम् इत्युक्ते। तत्र तद् स्पष्टतया अस्माभिः किञ्चित् पठनीयमस्ति। व्यवहारः सम्यक् भवति। अस्माकं जीवनाय यत्र कुत्रापि भवतु, जीवनाय ज्योतिषशास्त्रं पर्याप्तं भवति। अतः एव पूर्वम् अस्माकं ग्रामे एका श्रुतिः अस्ति, चिकित्सक ज्योतिष मन्त्रवादिनां गृहे गृहे भोजनमादरेण आहूय सर्वे आगच्छतु आगच्छतु इत्युक्त्वा भोजनं सर्वं ददाति। अन्यानि शास्त्राणि सुशिक्षितानि पानीयमात्रं न तु दापयन्ति। पानीयमपि न प्राप्तुं न शक्नुवन्ति। महावैयाकरणः इति कृत्वा एवं कर्तुं शक्यते, किन्तु जनाः न परिगण्यन्ते। तो ज्योतिषस्य एतादृश एकं महत्त्वमस्ति। सर्वेषां भावि विषये कौतुकं वर्तते, जिज्ञासा वर्तते। अतः यदि वयं वक्तुं शक्नुमः, इदानीं यदा वयम् एतस्य शास्त्रस्य यत्किमपि एकं शास्त्रं स्वीकृत्य वयम् इदानीं जैमिनीयशास्त्रं चेदपि जैमिनीयशास्त्रस्य एका पद्धतिः अस्ति। इदानीं सूत्रे लिखितं तस्य व्याख्याने स्पष्टीकृतं भाष्ये अनन्तरं तस्य प्रायोगिकपद्धतिः अपि अस्ति। तत्र इदानीं कृतव्याख्यानम् अस्माभिः वक्तुं न शक्यते। पञ्चमे गुरुः चेत् किं फलम् उक्तम् इदानीं वदति चेत् किं भवति चिन्तयतु। न भवति, व्याख्यानं तथा नास्ति। कारणं पूर्वदृष्ट्या तत्र आत्मकारकत्व निर्माणे किञ्चित् चिन्तनीयमस्ति। तदा भूतः गुरुः यदि पञ्चमे भवति तदा एष फलविशेषः इति अस्माभिः वक्तव्यं भवति। अतः ग्रन्थस्य पद्धतितः बाह्य व्याख्यानं यदा आगच्छति तदा भवति। अतः अस्माकं किं कार्यमस्ति, गुरुभक्त्या गुरुशुश्रूषया श्रद्धया उपासना कार्या ज्योतिषं तदुपास्महे इति सामान्यः न वदति, साक्षात् नारदः वदति। आचार्य नारदः 18 ज्योतिषशास्त्रप्रवर्तकेषु अग्रगण्यः आचार्य नारदः मुनिश्रेष्ठः वदति ज्योतिषं तदुपास्महे इति। अतः ज्योतिषस्य प्रवक्तारः वयं सर्वे ज्योतिषम् उपासनां कुर्मः। तदा एव अनिवार्य सन्दर्भे अनिवार्य प्रमाणं मनसि आगच्छति, व्याख्यानम् आगच्छति। दैवाधीनम् इति वयं वदामः। गुरुप्रसादः, जातकेपि गुरुः बृहस्पतिः सः प्रसीदः भवेत्। तादृश व्यवस्था अस्माभिः चिन्तनीया अस्ति। तदर्थं वयं परिश्रमं कुर्मः। छात्रदशायामेव वयं परिश्रमं कुर्मश्चेत् सम्यक् वयम् अग्रे प्रवेष्टुं शक्नुमः। तदर्थं भगवन्तः शङ्करपादाः भवताम् अनुग्रहं कुर्वन्तु इत्येव उक्त्वा विरमामि। धन्यवादाः। आचार्येभ्यः धन्यवादाः। सम्प्रति अभ्यागतयोः सम्माननं भविष्यति। तदर्थं निदेशकवर्यान्, ज्येष्ठान् प्राध्यापकान्, विद्याशाखीयप्रमुखांश्च सम्प्रार्थये। प्रथमम् ईश्वरभट्टवर्याणां सम्माननम्।
तद्भवतु, अनन्तरं स्वीकुर्मः। एवमेव आचार्याणाम् ईश्वरन्वर्याणां सभाजनं कुर्वन्तु इति प्रार्थये। सर्वेभ्योऽपि धन्यवादाः। इदानीं मध्ये एव कश्चन अन्यः कार्यक्रमः। सुधांशुकुमारवर्याः अत्र 2016 सेप्टेम्बर् 2 कार्यं कुर्वन्तः आसन्। इदानीं स्थानान्तरं प्राप्य पुरीस्थसदाशिवपरिसरं प्रति श्वः गच्छन्तः सन्ति। तेषां सौप्रस्थानिककार्यक्रमः इदानीं भविष्यति। एतेषाम् इच्छानुगुणं परिसरस्य वा विश्वविद्यालयस्य सर्वस्यापि सदस्यस्य बन्धुत्वेन सदस्याः स्वबन्धवः इति पश्यन्तः कुलपतिवर्याः एतेषाम् इच्छानुगुणं स्थानान्तरम् प्राददन्। एतेषाम् अत्र यदा उद्योगः प्राप्तः तदा एतेषां गुरुभिः उक्तं किञ्चित् विलम्बेन प्राप्तमासीत्। एतेषां मित्राणां प्रथमं प्राप्तं एतेभ्यः न लब्धमासीत्। अतः एतेषां गुरवः प्रसिद्धाः गणितज्ञाः श्रीपादभट्टवर्याः ते उक्तवन्तः सुधांशुः समीचीनः उत्तमः अस्ति, तस्य उत्तमस्थाने एव उद्योगः लब्धः, तत्रापि सच्चिदानन्दरूपवर्याणां कार्यकाले इदं प्राप्तमस्ति इति तैः उक्तमासीत्। एते इतः श्वः निर्गच्छन्ति, एतेषां सम्माननं कुर्वन्तु इति ज्येष्ठान् प्राध्यापकान् निर्देशकांश्च सम्प्रार्थये।
सुधांशुकुमारनन्दवर्यान् सम्प्रार्थये किञ्चिदिव अस्मान् उद्दिश्य वदन्तु इति। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। किं वा वदामि, अत्र 2016 सेप्टेम्बर् मासस्य द्वितीयदिनाङ्के अत्र जॉइन मम जातं। तत्र राष्ट्रियसंस्कृतसंस्थानम् आसीत् तस्मिन् समये। इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयः अस्ति। अत्र एतावत् पर्यन्तं मम 9 वर्षाणि अत्र अतीतानि। सर्वेषां ज्येष्ठानाम् आशीर्वादवशात्, मातुः जगन्मातुः शारदाम्बायाः आशीर्वादवशात् एवं च गुरूणाम् आशीर्वादवशात् भवतां सर्वेषां छात्राणाम् अन्येषां च सर्वेषाम् अध्यापकानां ज्येष्ठानां सर्वेषाम् आशीर्वादवशात् 9 वर्षाणि उत्तमरूपेण एव तत्र कार्यं मया सम्पादितं। किं पुनः वक्तुमपि यावत् सौविध्यम् अत्र शृङ्गगिरौ मया लब्धमस्ति तत्तु मम मनसि सर्वदा तिष्ठति एव। पुनः तत्र वक्तव्यं, त्रिभिः नन्दैः तत्र सच्चिदानन्द सार्तदासन्, प्रोफेसर् ए पि सच्चिदानन्दः, पुनः रमानन्दः, पुनः सुधांशुकुमारनन्दः इति मम नाम स्वयं। त्रिभिः नन्दैः 2016 तमे वर्षे आरब्धस्य अस्य वास्तुज्योतिष डिप्लोमा पाठ्यक्रमस्य ऐषमः नन्दसंवत्सरः। नन्द इत्युक्तौ नवसङ्ख्या। इदानीं नवसंवत्सरः चलति। नन्दसंवत्सरः 9 वर्षाणि, 9 वर्षम् इदानीं चलति। मम महत् सौभाग्यं यत् माता शारदा माम् अस्मिन् क्षेत्रे नन्दसङ्ख्या परिमितम् एव वर्षं सेवां विधातुम् अवसरं कल्पितवती आसीत्। तद् मम एकं सौभाग्यं। शारदाम्बायाः अनुकम्पया तथा च जगद्गुरूणाम् आशीर्वादकारणात् सर्वेषां छात्राणां, कर्मचारिणाम् एवं च अध्यापकानां च सहयोगवशात् निर्विघ्नतया सः कालः पूरितः। पुनः जगन्नाथक्षेत्रे श्री सदाशिव परिसरे सेवायाः अवसरः प्राप्तः। शृङ्गगिरौ यानि 9 वर्षाणि अतीतानि तानि तु अविस्मरणीयानि भवन्ति। काले काले ज्येष्ठानां मार्गदर्शनवशात् मया महान् अनुभवः प्राप्तः। अस्माकं कार्यालयसदस्यानां तत्रापि विशिष्य गुरुराजभट्टानां सहयोगस्तु सर्वदा निश्चयेन स्मरामि। सर्वेषां ज्येष्ठानां, सहनिदेशकानाम् एवं निदेशकानाम्, आचार्याणां, हंसधर झावर्याणां मार्गदर्शनम् आशिषं च सर्वदा एवमेव भवतु इत्यपि प्रार्थयामि। पुनः ज्योतिषविद्याशाखायाः समन्वयकाः विजयानन्द अडिग महोदयानां कार्यशैलीम् एवं वास्तुज्योतिष प्राध्यापकः रमानन्द महोदयः तस्य नित्य बन्धुत्वपूर्ण व्यवहारं कथं वा विस्मरयितुं शक्नोमि। ज्योतिष प्राध्यापकयोः ब्रजेश अभिषेक महोदययोः व्यवहारः सर्वदा अत्यन्तम् आनन्दमपि जनयति। परिसरस्य मनोहर परिवेशः, शुद्ध वातावरणं, भवतां सर्वेषां सहयोगः, छात्राणाम् अध्ययनशैली, प्राध्यापकानाम् अध्यापनकौशलम्, एतत् सर्वम् अविस्मरणीयं भवत्येव।
अस्मिन् अवसरे सर्वेषां कृते मम प्रणामाञ्जलिं निवेदयामि। पुनश्च कस्यचित् मनसि क्वचित् मम ज्ञानवशात् अथवा अज्ञानवशात् वा क्वचित् मया दोषः आचरितः चेत्, त्रुटिः अस्ति चेत् मामपि क्षमां कुर्वन्तु इत्यपि निवेदयामि। सर्वेभ्यो धन्यवादाः, नमस्कारः। किं वक्तुं मुखे किमपि नागच्छति, तावत् परिसरात् प्राप्तवान्। प्रथम उद्योगः अत्र आसीत्, किञ्चित् तत्र अन्यापि कापि समस्या अत्र नास्ति। तत्र क्वचित् परिस्थितिवशात् किञ्चित् तत्र गन्तव्यं भवति स्वग्रामं प्रति इति क्वचित् मया इदानीं प्राग् 15 दिनेभ्यः 15 दिनानि एव भवन्ति तत्र प्रार्थितवान् मुख्यालयं। ततः किञ्चित् तत्र प्राप्तं। तदर्थम् अस्मिन् अवसरे एतद् मम महत् इतोपि सौभाग्यम्। अद्य कश्चन तत्र अहमपि न जानामि एतद् अस्ति इति। अद्य 2 वादने मया श्रुतं, ततः प्राग् अहमपि न जानामि सम्यक्तया। इदानीं 5 वादने मेसेज् स्थापितवन्तः 4:45 5 वादने आगच्छन्तु इति। तावत्पर्यन्तं सम्यक्तया अहं न जानामि एव। एवं मम इतोपि सौभाग्यम्, अद्य अस्माकं विभागाध्यक्षाः अपि ईश्वरभट्टवर्याः अत्र सन्ति। पुनश्च अस्माकम् अतिथयः ईश्वरन् वर्यः अपि अत्र सन्ति। एवम् अस्मिन् अवसरे अस्माकं कुलसचिवाः सन्ति, तेषां कृते एवं च कुलपतीनां कृते अपि अहं तत्र धन्यवादान् अपि निवेदयामि। सर्वेषां कृते धन्यवादाः, नमस्कारः। कार्यक्रमस्य अन्तिमः घट्टः धन्यवादाविष्कृतिः। अध्यक्षाणां भाषणम् आचार्यान् निवेदये अध्यक्षभाषणेन अस्मान् अनुगृह्णन्तु इति। ॐ यं शैवासमुपासते शिवेते ब्रह्मीति वेदान्तिनो बौद्धा बोध्येते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैन शासनरता कर्मेति मीमांसकाः सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम। मान्याः अद्यतन सभायाः मुख्यभूताः विभूतयः, तत्र विशिष्य अस्माकं विश्वविद्यालयस्य ज्योतिषविभागाध्यक्षाः आचार्यप्रवराः सहृदयाः स्वनामधन्याः त्रिकाल मर्मज्ञाः त्रिस्कन्ध ज्योतिषमर्मज्ञाः आचार्याः ईश्वर भट्ट महोदयाः, तद्वदेव ज्योतिषमूर्तयः ज्योतिषशास्त्रे कृतभूरि परिश्रमाः आचार्यप्रवराः EM ईश्वरन् महोदयाः, ज्योतिष विभागाध्यक्षाः सर्वकारीय संस्कृत पाठशाला त्रिपुणी तुरा, सभायां विराजमानाः आचार्यप्रवराः होल्लाजी महोदयाः, बालाजी महोदयाः, राघवेंद्र जी महोदयाः, ज्योतिष विभाग समन्वयकाः
विजयानंद जी महोदयाः, संचालकाः रमानंद जी महोदयाः, सौप्रस्थानिकाः येषाम् इदानीम् अस्माभिः सम्पादिताः आचार्याः सुधांशुकुमार नन्दमहोदयाः, अन्येपि अस्माकं मित्रमणयः, प्रेयांसः छात्राः छात्र्यश्च। वस्तुतः सतां सद्भिः संगः कथमपि हि पूर्णेन भवति। कालोऽयम् अत्यन्तम् अस्माकं कृते, अस्माकं छात्राणां कृते, अस्माकं ज्योतिष विदुषां कृते, परिसरस्य कृते अत्यन्तं सौभाग्यजनकः अस्ति। यतः इदानीम् अस्मिन् कार्यक्रमे अस्माभिः तथाभूताः मुख्यातिथयः, शास्त्रमूर्तयः सम्प्राप्ताः। वस्तुतः कार्यक्रमः अक्टोबर् मासे एव सम्पादनीयः आसीत्, किन्तु कश्चिदपि कार्यक्रमः, किमपि कार्यं तदैव भवति यदा भवितव्यं भवति। मन्ये अद्यैव सः क्षणः आसीत्, कालः आसीत्, यतः कुलपतिवर्याणाम्, आचार्याणां, वर्खेड़ी महाशयानां संकेतः आसीत् यत् आचार्याः ईश्वरन् महाभागाः आहवातव्याः। तदनुरोधेन तदनुसारं श्रीमन्तः दूरभाषेण श्रीमद्भिः सम्पर्कः साधितः। झटित्येव एते उक्तवन्तः, अस्तु अहं वच्मि विचार्य। तथा अग्रिमे एव दिने श्रीमतां स्वीकृतिः आगता, अहम् आगच्छामि इति। अतः तत्र कश्चिदपि परिश्रमः न जातः, सहसा एव सहजतया एव अस्माकं विद्वद्भिः, मुख्यातिथिभिः, सारस्वतातिथिभिः स्वीकृतिः दत्ता। तद्वदेव आचार्याः ईश्वरभट्टमहोदयाः ये अत्यन्तं, ते अपि अत्यन्तं व्यस्ताः भवन्ति, वयं सर्वे जानीमहे। बहुविध कार्यभारः भवति तेषां शिरसि, सर्वदैव ते व्यस्ताः एव भवन्ति शैक्षणिक कार्ये, सारस्वत कार्ये। किन्तु अस्माकं स्नेहवशात्, अस्माकं प्रार्थनाम् अङ्गीकृत्य ते अपि झटित्येव स्वीकृतिं दत्तवन्तः। तथा अत्यन्तं कष्टम् ऊढ्वा, सः माने डायरेक्ट फ्लाइट अपि न प्राप्तम् एभिः। तत्र ग्वालियर पर्यन्तं फ्लाइट तः, ततः रेलयानतः समागत्य कथं कष्टं जायते। किन्तु आन्तरः कोऽपि हेतुः भवति स्नेहे। तन्मन्ये स एव तत् स्नेहः तत्र माने आकर्षण कारणं श्रीमतां श्री ईश्वरभट्ट महोदयानां विषये अस्ति। अतः अत्यन्तम् उपकृताः वयं भवतां उभयेषां विदुषाम् आगमनेन अयं परिसरः, अयं ज्योतिष विभागः नूनमेव उपकृतः अस्ति। एतदर्थं हृदयेन कार्तज्ञं व्याहरामि। अस्मिन्नेव क्षणे अस्माकं मित्रं सुधांशुकुमार नंद वर्यः इदानीं
अस्माभिः तत्र समादृतः सौप्रस्थानिकेन सभाजितः इति इत्यपि सौभाग्यम् एतेषां योगदानं नूनमेव अविस्मरणीयमस्ति। इदानीमपि आचार्याः रामचन्द्रुलु बालाजी महोदयाः कथयन्तः आसन् यत् एतदनन्तरं कः छात्रावासस्य कार्यं तथा करिष्यति। सत्यमस्ति, किन्तु एते गृहं गच्छन्ति, अतः अत्यन्तम् एतेषां कृते अपि प्रसन्नता, अस्माकमपि सन्तोषः अस्ति। अस्तु, नववर्षाणि यावत् अत्र सेवां कृत्वा गच्छन्ति स्वगृहं प्रति, अतः गृहस्यापि आनन्दम् अनुभविष्यन्ति। अतः अस्माकं शुभकामना, अस्माकं पक्षतः शुभकामनाः सन्ति। इदानीम् अस्याः संगोष्ठ्याः विषयः आसीत् शिक्षा क्षेत्रस्य चयने ज्योतिषशास्त्रस्य भूमिका इति विषयः मुख्यालयेन एव दत्तः अस्ति, अस्माकं चिन्तनं नास्ति। तत एव एकं पत्रम् आगतं यत्र मम नाम आसीत्। प्रोजेक्ट् भवत्कृते माने भवन् निवेदितं प्रोजेक्ट् स्वीकृतं जातमस्ति। अस्तु, अहेतुकी कृपा इत्येव भवति। भवतु, स्वप्ने कदाचित् निवेदनं कृतं मया, तद् आगतं स्वीकृतं। तस्य निर्वहणम् इदानीं मन्ये षड्मासतः अद्य जातमस्ति। सौभाग्यं यतः एतेषाम् आगमनं शुभागमनं सञ्जातं। शिक्षाक्षेत्रस्य चयने ज्योतिषशास्त्रस्य भूमिका इति प्रासङ्गिकः समसामयिकः विषयः अस्ति। विषयं दृष्ट्वा मनः प्रसन्नं जातं यत् अस्तु, विषयस्तु समसामयिकः अस्ति। तथा अस्माकम् अतिथयः अपि सम्प्राप्ताः यत् अत्यन्तं गहनतया एभिः छात्राणां प्रति उद्बोधनं कृतं। द्वाभ्यामपि तथैव, द्वयोः अपि तथैव उद्बोधनं विलक्षणम् आसीत्, ज्ञानप्रदम्। अस्माकं छात्राः नूनमेव अत्यन्तम् उपकृताः सन्ति, वयमपि सन्तुष्टाः स्मः। अतः एतत् कृते अपि एतेषां विदुषां कृते आधमर्यं वच्मि। इदानीं समयः अत्यन्तम् अतिवाहितः अस्ति, बहु किमपि वक्तुं न शक्यते। तत्र शिक्षाक्षेत्रस्य चयनं किं, वयं मानवाः स्मः। मनुष्यः यास्काचार्यः कथयति यत् मत्वा कर्माणि सिद्ध्यन्ति इति मनुष्याः। अर्थात् यः प्राणी सम्यक्तया मननं कृत्वा यत्किमपि कार्यं करोति तद् विचार्य सुविचार्य एव करोति, एवं भूतः यः प्राणी अस्ति स एव मानवः मनुष्यः अस्ति। मत्वा कर्माणि सिद्ध्यन्ति इति मनुष्याः। तत्र सर्वविधं कार्यं अस्माभिः मनुष्यैः विचार्य एव क्रियते। यदि चेत् एवं न क्रियते तदा वस्तुतः मनुष्य पदभाजाः न स्मः वयं, न स्मः। अतः अस्माकं यत्किमपि कार्यं भवति सुविचार्य एव भवति। तत्र शिक्षाक्षेत्रं यदा खलु बालः अग्रे गच्छति अध्ययनक्रमे, तदा पितॄणां जिज्ञासा भवति यत् मम बालकः बालिका स किं पठेत्, कस्य शास्त्रस्य अध्ययनं कुर्यात्, येन एतस्य कल्याणं भवेत्, येन आजीविकोपलब्धिः भवेत् इति महती चिन्ता भवति, जिज्ञासा भवति। अतः एषः एवं भूतः विचारः अपि मनुष्यस्यैव तत्र लक्षणमध्ये अन्तर्गतः भवति, अन्तर्भूतः भवति। तत्र शिक्षाक्षेत्रम् अस्माकं तु शिष्याः, बालकाः, बालिकाः, छात्राः, छात्र्यः सर्वेपि बहवः तत्र विविध विषयान् अधिकृत्य
एतत् सम्बन्धे एव स्वीयां प्रस्तुतिं कृतवन्तः। तत्र अस्माकं विद्याशाखा प्रमुखेन ज्योतिष विद्याशाखा प्रमुखेनापि तत्र विशिष्य किं जैमिनी सूत्रम् अधिकृत्य महर्षि जैमिनी मुनि कृतं जैमिनी सूत्रम् अस्ति। वस्तुतः सूत्ररूपम् अस्ति तत्र सर्वमपि सर्वोपि विषयः सूत्ररूपे एव महर्षि जैमिनिना लिखितं। तत्र शिक्षा विषयकः विचारः, राजयोग विषयकः विचारः, यतः शिक्षायाः राजयोगस्य यथा कथञ्चित् सम्बन्धः अपि भवति। शिक्षा प्राप्तिः क्रियते, तदनन्तरम् एवमपि भावः भवत्येव यत् किम् अस्माकं बालस्य कृते राजयोगः अस्ति वा, राजकीयपदं प्राप्स्यति वा, एवं राजकीयसेवायां गच्छति वा, तत् एवम् अद्य राजयोगः नाम राजकीयसेवायोगः प्रायः एवं वक्तुं शक्यते। तत्र बुद्धिमद् योगः एवं विषयत्रयम् अधिकृत्य आचार्य महर्षि जैमिनिना प्रथमाध्यायस्य द्वितीये पादे तथा तृतीये पादे बहु किमपि चर्चितं, वर्णनं विहितं तद्विषये। तत्र वस्तुतः आचार्य जैमिनिना यतः तत्र बहवः विषयाः न सन्ति तत्र जैमिनीसूत्रे, किन्तु मुख्यभूताः तेषां दृष्टिपथे ये मुख्यभूताः विषयाः आसन् तेषां सर्वेषां विषयाणां सूत्ररूपेण तत्र विवेचनं कृतं तेन जैमिनिमुनिना। तत्र मुख्यरूपेण जैमिनिमुनेः चिन्तनं दृश्यते यत् आत्मकारकस्य प्राथम्यं प्रामुख्यं तत्र तेन कल्पितम्। आत्मकारकः को नाम आत्मकारकः जानन्ति एव भवन्तः यत् आत्मा किं भवति, मनः किं भवति, तथा शरीरं किं भवति। यथा अस्माकं शरीरम् अस्ति, अत्र कश्चित् आत्मा अस्ति, किमपि मनः अस्ति तत्र, तथा शरीरं तु अस्त्येव। एवं त्रयाणां संयोगेन वस्तुतः प्राणी भवति। तत्र एतेषां त्रयाणां यथा प्राथम्यम् अस्ति, तत्रापि तत्र त्रिषु विषयेषु आत्मा सर्वतः प्राथम्यं भजते। यतः भगवान् सूर्यः कः अस्ति, इदानीं वयं खगोले पठामः यत् खगोलस्य ब्रह्माण्डस्य मध्ये कः अस्ति, ब्रह्माण्डस्य मध्ये कः अस्ति, सूर्यः अथवा पृथ्वी। वस्तुतः सूर्य आत्मा, वस्तुतः सूर्यः अस्ति, किन्तु भूकेन्द्रिकं चिन्तनम् अस्माकं अस्ति, यतः पृथ्वीतः एव सर्वोपि विचारः अस्माभिः विधीयते। अत एव भूकेन्द्रिकं तत्र चिन्तनं गणना इत्यादिकम् अस्ति, किन्तु वस्तुगत्या सूर्य एव संसारस्य जगतः सूर्य आत्मा जगतस्तस्थुषस्व वेदः कथयति। तत्र सूर्य आत्मा अस्ति। अत्र आत्मकारकः यथा तत् सूर्यः तु समग्रस्य संसारस्य यथा आत्मा भवति, यथा देशः अस्माकं देशः अस्ति भारतदेशः, तत्र एकः केन्द्रसर्वकारः भवति, केन्द्रसर्वकारः, तत्र अपरः भवति राज्यसर्वकारः। तत्र केन्द्रसर्वकारस्य यः प्रधानः भवति सः अस्ति, अर्थात् सः अस्ति समग्रस्य जीवमात्रस्य आत्मनः प्रतिनिधित्वं करोति सूर्यः, किन्तु व्यक्तिविशेषस्य आत्मनः प्रतिनिधित्वं तत्र राज्य सर्वकारवत् आत्मकारकः करोति। आत्मकारकः कः भवति, छात्रः जानाति, छात्रः जानन्ति एव। आत्मकारकः कः भवति, नैव। आत्मग्रहेषु आत्मकारकः प्रत्येकं जनस्य
कुण्डली मध्ये कश्चन एकः ग्रहः आत्मकारकः भवति, ततः तदनन्तरम् अमात्यकारकः भवति। आत्माधिकः कलादिभिर्न भोगः सप्तानाम् अष्टानां वा इति जैमिनी कथयति। आत्मा भवति, आत्मा कारकः भवति, न भोगः ग्रहः, कः ग्रहः कलादिभिः जः अधिकः भवति, अर्थात अंश ग्रह स्पष्ट ग्रहाः साध्यन्ते अस्माभिः, तत्र अंशाधिक्यं यस्य ग्रहस्य सर्वतः अधिकं भवति स ग्रहः आत्मकारकः कथ्यते। तस्य आत्मकारकस्य अत्यन्तं महत्त्वं भवति। स्वइष्टे अस्माकम् आचार्यैः उक्तं स्वइष्टे बन्धमोक्षयोः, महर्षि जैमिनिः कथयति, मन एव मनुष्याणां कारणं मोक्षबन्धयोः, स्वइष्टे बन्धमोक्षयोः, सः आत्मा आत्मकारकः बन्धस्य मोक्षस्य च कारणं भवति। अर्थात् सः यदि प्रबलः अस्ति तदा मोक्षः अर्थात् किमपि कर्तुं शक्नोति सः। यदि चेत् अत्यन्तं प्रबलः अस्ति कथं भवति, यथा एकं यानम् अस्ति, ट्रक् यानम् अस्ति, ट्रक् यानं कुतः आनीतं, तत् टाटातः आनीतं, तस्य शरीरम् अत्यन्तं दृढम् अस्ति। शरीरं ततः टाटातः क्रीतं यानम् अस्ति, शरीरं दृढम् अस्ति, भवतु शरीरस्य दृढता तु अपेक्षिता अस्ति कार्यकरणे, क्षमता तत्र सार्थक्यं भवति क्षमतायाः, किन्तु केवलं यानेनैव कार्यं न चलति, तत्र ड्रैवर् अपि अपेक्षितं भवति, योग्यः ड्रैवर् भवेत्। ड्रैवर् कः? मनः। ड्रैवर् कः? मनः। केवलं मनसा अथवा दृढ यानेन कार्यं न चलति, तत्र हॉर्स पावर अपेक्षितं भवति। हॉर्स पावर किम? आत्मा शक्ति, अंतः शक्ति, अंतः शक्ति अपि अपेक्षिते, मनः अपि तत्र सुंदरं दृढम् अपेक्षिते, तथा शरीरम् अपि दृढम् अपेक्षिते। तत्र तद्वदेव प्राणिनां मनुष्यस्य शरीरे तत्र आत्मा कश्चन भवति, किमपि कश्चन भवति, तत्र आत्मकारकः भवति, आत्मसम्बन्धी विशिष्टः ग्रहः आत्मकारकः भवति। तस्य आत्मकारकग्रहस्य अत्यन्तं महत्त्वं भवति। तदेव चिन्तनम् अस्ति जैमिनिमुनेः, आत्मकारकग्रह, तत्रापि आत्मकारकग्रहः यस्य राशेः नवमांशे भवति स आत्मकारक नवमांशः कथ्यते। संक्षेपेण आत्मकारकांशः अपि कथ्यते। तस्य आत्मकारकांशस्य सर्वत्रैव आत्मकारकांशः इति शब्दः अस्ति। सम्पूर्णः शब्दः कथमस्ति? आत्मकारकस्य नवमांशः अस्ति, तस्य अत्यन्तं महत्त्वं भवति। तत्र शिक्षायाः चयने अपि अत्यन्तं महत्त्वं भवति आत्मकारकांशस्य। अर्थात आत्मकारकांशे के ग्रहाः स्थिताः सन्ति, आत्मकारकांशोपरि केषां ग्रहाणां दृष्टिः अस्ति, आत्मकारकांशग्रहेण आत्मकारकांशस्थग्रहेण के ग्रहाः, कः ग्रहः स्थितः अस्ति, तत् सर्वमपि तत्र प्रपञ्चितम् अस्ति। शिक्षायाः विद्यायाः चयने बुद्धेः तत्र ज्ञाने यद् बुद्धिमान् भविष्यति, मूर्खः भविष्यति, जडः भविष्यति, वैद्यः भविष्यति, विषवैद्यः भविष्यति। गुरवः ज्योतिष विद्याशाखायाः समन्वयकाः तत्र उक्तवन्तः एव, तत्र आत्मकारकांशस्य महत्त्वम् अत्यन्तं भवति। तत्रापि आत्मकारकांशा द्वितीयस्थानं यद् भवति तत्रापि विचार्यते, तेनापि स्थानेन विचार्यते शिक्षा सम्बन्धी विषयाः। पुत्रः तृतीय भावात् पंचम भावात्, यथा अस्माकम् अतिथयः उक्तवन्तः यत् द्वितीय भावस्य, तद् द्वितीय भवतु मने लग्नात् द्वितीय भावः,
तस्य महत्वम् अस्त्येव। पंचम भावस्य महत्वं लग्नात् तद्वदेव आत्मकारकात् अपि प्रथम भावः, द्वितीय भावः, पंचम भावः, तृतीय भावः, एते सर्वेपि भावाः स्थानानि महत्वपूर्णानि भवन्ति शिक्षाक्षेत्रस्य चयने। इदानीं समयः नास्ति, ततः समयः अत्यन्तम् अधिकः जातः अस्ति। विषयास्तु गुरुभिः आचार्यैः अतिथिभिः बहु विशदेन प्रतिपादिताः सन्त्येव। अस्माकं प्राध्यापकैः अपि अत्यन्तं सुन्दरतया तत्र उपस्थापनं विहितं। छात्रैः अपि महान् प्रयासः कृतः अस्ति, अत्यन्तं संतोषकारकः प्रयासः। अतः भवतां सर्वेषां आचार्याणां कृते तु तत्र कार्तज्ञं बिभर्मि, छात्राणां कृते आशीर्वादं ददामि। तत् एवमेव सोत्साहं भागं गृह्णन्तु, शास्त्रे परिश्रमं कुर्वन्तु। अधिकं नोक्त्वा सर्वेषां प्रति कार्तज्ञं व्याहृत्य विरमामि विस्तरात्। धन्यवादाः। आचार्येभ्यः धन्यवादाः। इदानीं सर्वेभ्योऽपि कार्तज्ञं वितन्वन्ति इजान्दडिगवर्याः। श्रीगुरुभ्यो नमः। अधिमञ्चम् उपमञ्चं च उपविष्टान् नत्वा उपोपविष्टान् अपि नत्वा कृतस्य प्रतिकर्तव्यम् एष धर्मः सनातनः इति वाणीम् अनुसरन् येषां सहयोगेन अयं कार्यक्रमः, इयं राष्ट्रीयसङ्गोष्ठी सम्पन्ना, तेभ्यः नमोवाकं वितनोमि। तत्रादौ अस्माकं परिसराय एतत् कार्यं कर्तुम् आदेशं दत्तवन्तः अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतयः मान्याः श्रीनिवासवरखेडिवर्याः, एवञ्च कुलसचिवाः मुरलीकृष्णवर्याः, अपि च परियोजना अध्यक्षाः मधुकेश्वरभट्टवर्याः, सुनीता महाभागाश्च। एतेभ्यः सर्वेभ्योऽपि अहम् एकतन्त्रेण कार्तज्ञं निवेदयामि। एतेभ्यः धन्यवादाः। अपि च अस्माकम् आह्वानम् उररीकृत्य सुदूरात् बहुषु कार्येषु सत्स्वपि समागताः वर्तन्ते आचार्याः ईश्वरभट्टवर्याः, ज्योतिषविभागस्य अध्यक्षाः। ह्यः एव क्वचित् IQAC मीटिङ्ग् इत्यादिकमपि आसीत् तेषां कृते। पुनः श्वः अन्येषु कार्येषु व्यापृताः भवन्ति। तथापि अस्माकं परिसरे एतत् कार्यं सम्भवति इति धिया समागताः वर्तन्ते। एतेभ्यः अहं समितिपक्षतः विद्याशाखापक्षतश्च कार्तज्ञं विनिवेदयामि। आचार्येभ्यः ईश्वरभट्टवर्येभ्यः धन्यवादः। एवञ्च सुदूरात् केरलात् एर्नाकुलं प्रदेशात् शृङ्गगिरिक्षेत्रस्य दर्शनं, गुरूणां दर्शनं च भवतु इत्यपि विचिन्त्य अस्माकमुपरि प्रेम्णा समागताः वर्तन्ते आचार्याः EN ईश्वरन्वर्याः। सर्वकारीयसंस्कृतपाठशाला त्रिपुणत्तूर इत्यत्र ज्योतिषविभागस्य अध्यक्षाः भवन्ति। एतेभ्यः अपि अहं कार्तज्ञं विनिवेदयामि। अग्रिमेऽपि काले एतेषां व्याख्यानं भवतु इति अहं निवेदयामि आचार्याणां कृते। अपि च सर्वस्यापि कार्यस्य अध्यक्षाः भवन्ति अस्माकं निदेशकाः। वस्तुतः एतत् कार्यं पूर्वमेव सम्पादनीयम् आसीत्, तथापि दीर्घसूत्रता मया एव सम्पादिता अस्य कार्यस्य। मध्ये आचार्याः बहुवारं प्रोत्साहमपि प्रायच्छन्, कदा कुर्मः, कदा समापयामः, मार्च् मासान्तः आगच्छति इति। अतः आचार्येभ्यः हंसधरझावर्येभ्यः, परिसरनिदेशकेभ्यः अहं कार्तज्ञं विनिवेदयामि। आचार्येभ्यः धन्यवादाः। अपि च आचार्याः माम् आदिष्टवन्तः, अहम् अन्येभ्यः इति एवं स्थितिः अस्ति। अत्र कार्यं सम्पादितम् अस्माकं विभागीयैः अध्यापकैः। अत्र प्रमुखाः डाक्टर् रमानन्दभट्टवर्याः, डाक्टर् सुधांशुकुमारनन्दवर्याः, डाक्टर् ब्रजेश पाठकवर्याः, डाक्टर् अभिषेक
गौतमवर्याश्च एतेभ्यः सर्वेभ्यः अपि अध्यापकेभ्यः अहं कार्तज्ञं विनिवेदयामि। कृपया अत्र आगत्य एवम् स्यूतं स्वीकुर्वन्तु इति एवम्। अपि च अत्र सम्पूर्णसहयोगः कृतः डाक्टर् रवीश्वर्यैः पुनः संयुक्ता महाभागया। अत्र रेकार्डिङ्ग् अपि कर्तव्यम् इति संस्थानात् एव आदेशः प्राप्तः अस्ति। यः कोऽपि कार्यक्रमः भवतु तत्र एते एव सर्वं कार्यं सम्पादयन्ति, यत् मुख्यं भवति तत्। अतः अहं डाक्टर् रवीश्वर्यान् अत्र आह्वयामि, ते आगत्य कृतज्ञता द्योतकं स्यूतं स्वीकुर्वन्तु इति। संयुक्ता महाभागामपि आह्वयामि, कृपया अत्र आगत्य स्यूतं स्वीकुर्वन्तु इति। अपि च कार्यालये सहयोगं प्रायच्छन् पूर्वमपि गुरुराजभट्टावर्याः अपि बहुवारं स्मारितवन्तः एतत् कार्यं शीघ्रं सम्पादयन्तु इति। ते तु इदानीम् अत्र न सन्ति। पुनः कार्यालये ये सहयोगं कृतवन्तः तेभ्यः अपि एकवाक्येन अहं कार्तज्ञं विनिवेदयामि। अपि च अस्माकं छात्राः सर्वमपि कार्यं कृतवन्तः। पुनः पत्रप्रस्तुतिमपि झटिति PPT माध्यमेन एवं सम्यक् कृत्वा प्रदर्शितवन्तः सर्वेभ्यः छात्रेभ्यः। पुनः केचन तत्र प्रयागं प्रति गत्वा अद्यैव प्रातः आगताः, तथापि तेषां सहयोगः प्राप्तः वर्तते। सर्वेभ्यः छात्रेभ्यः अपि अहं कार्तज्ञं विनिवेद्य विस्तरात् विरमामि। नमस्कारः। अडिगवर्यैः उक्तं सर्वैः कार्यं कृतमिति, किन्तु सर्वे जानन्ति तैरेव कृतमस्ति। अद्य अस्माभिः कृतं तत् पूर्वतनं कार्यं सर्वं तैरेव कृतमस्ति, साधितमस्ति। अतः तेभ्योऽपि धन्यवादम् आविष्करोमि। निदेशकान् सम्प्राप्य राष्ट्रगीतेन सह समारोहस्य विसर्जनम्।